अब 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 यसरी दिनु होइन पण्डितजी, यसो गरेर यहाँबाट ए यहाँबाट यहाँबाट दिन थालौँ। देब्रे खुट्टो मोड्न पनि सक्नुहुन्छ अगर मोडेर देब्रे खुट्टो यसरी बसेँ तर यसरी पर्दैन। ठिकै छ, केही छ होइन। भूर्भुवः मन्त्र सुन्दै गर्नु पर्यो है। हजुर तस्मै सदा नमः, तिन खेप तस्मै सदा नमः। अझै कोल्ट्याउनु, अझै हात कोल्ट्याउनु। सोमस्त्रिपेतामिदं त्रिदकं तस्मै सदा नमः, तस्मै सदा नमः, तस्मै सदा आयु। यमस्त्रिपेतामिदं त्रिदकं तस्मै सदा नमः, तस्मै सदा नमः, तस्मै सदा नमः। अर्यमस्त्रिपेतामिदं त्रिदकं तस्मै सदा नमः, तस्मै सदा नमः, तस्मै सदा नमः। अग्निघातस्त्रिपेतामिदं त्रिदकं तेभ्यः सदा नमः, तेभ्यः सदा नमः, तेभ्यः सदा नमः। ॐ सोमपास्त्रिपेतामिदं त्रिदकं तेभ्यः सदा नमः, तेभ्यः सदा नमः, तेभ्यः सदा नमः। ॐ परिखलस्त्रिपेतामिदं त्रिदकं तेभ्यः सदा नमः, तेभ्यः सदा नमः, तेभ्यः सदा नमः। ॐ यमाय नमः, ॐ यमाय नमः, ॐ यमाय नमः। ॐ धर्मराज।